ओमस्यं श्रीचण्डीकवचस्यं ब्रह्मा ऋषिहनोषोपछन्दः चामुण्डा देवताम् अङ्गन्या सुक्तमातरो बीजं दिगबन्ध देवतास्तत्त्वं श्रीजगदम्बाभिद्यरथे सप्तति पाठाङ्गत्वेन जपे विनियोगः। ओम नमः चण्डिकायै। मार्कण्डेय उवाच ओं जातगुहायं परमं लोके सर्वरक्षाकरं नृणां जानकस्य चिराख्यातं तन्मे ब्रूहि पितामहं। ब्रह्मोवाच अस्ति गुहाय तमं विप्रा सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुनिं। प्रथमं शैलपुत्री च द्वितीयं रामचारिणीं तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पायञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति षष्ठमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्माणैव महात्मनाम् अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणें भीषामे दुर्गमे चैव भोयरताः शरणं गतः न तेषां जायते किञ्चिदशुभं रणं संकटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते। ये त्वां स्मरन्ति देवेशी रक्षसे तान् संशयः प्रेतसंस्थादुचामुण्डा वाराही महिषासनाम् ऐन्द्रियगाजसमारूढा वैष्णवी गरुडासनां माहेश्वरी वृषारूढा कौमारी शिखीवाहनां लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहनां ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्वितः नानाभरणशोभाढ्या नानारत्नोपशोभितः दृश्यन्ते रथमारूढा देव्यः क्रोधः समाकुलः शङ्खं चक्रं गदं शक्तिं हलं च मुसलायुधं खेटकं तोमारं चैव परशं पाशमेव च कुन्दायुधं त्रिशूलं च सारङ्गम् आयुधमुत्तमं दैत्यानां देहनाशाय भक्तानाम् अभयाय च धारयन्त्यायुधानीतं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनीं त्राहि मां देवी दुष्प्रेक्षायै शत्रूणां भयवर्धिनीं प्राच्यां रक्षतु मामेन्द्री आग्नेयामग्निदेवता दक्षिणे वतु वाराही नैरहरित्यां खड्गधारिणीं प्रतीच्यां वारुणी रक्षेद् वायव्यां मृगवाहिनीं उदीच्यां वादकौमारी ऐशन्यां शूलधारिणीं ऊर्ध्वं ब्रह्माणि मे रक्षेत् दशतरवैष्णवी तथा एवं दशदिशो रक्षेत् चामुण्डासो वाहनां जजामे साग्रतः पातु विजया पातु प्रेषतः अजिता वाम परस्वेतु दक्षिणे चापराजिता शेखामोद्योतने रक्षेतु मां मूर्धने व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेत यशस्विनीं त्रिनेत्र च भ्रुवोर्मध्ये जमघण्टाशनासिके शङ्खिनी चक्षुषर्मध्ये सूत्र्युर्द्वारवासिनीं कपोलोकालिका रक्षति कर्णमूले तु साङ्गरीं नासिकायां सुगन्धा च उतरोष्ठे च चर्चिकाम् अधरे चामृतगौला जिह्वायां च सरस्वतीं दन्तं रक्षति कौमारीं कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षति वाचं मे सर्वमङ्गलां ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरीं नीलग्रीवावहे कण्ठे नालिकां नलकोबरीं स्कन्धयो खड्गिनी रक्षति बाहुमें वज्रधारिणी हस्तैर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीषु च नखाञ्चूलेश्वरी रक्षति कुक्षौ रक्षति कूलेश्वरीं स्तनौ रक्षति महादेवी मनः शोकविनाशिनीं हृदये ललिता देवी उदरे शूलधारिणीं नाभौ च कामिनी रक्षति गुहायेश्वरी तथा पूतना कामिका मेढ्रं भूते महिषवाहिनीं कटयं भगवती रक्षे जाननी विन्ध्यवासिनीं जङ्घे महाबला रक्षे सर्वकामप्रदायिनीं गुल्फयोर्नारसिंही च पादपृष्ठे तु तेजसीं पादाङ्गुलीषु श्रीरक्षेत्
पादाधस्थलवासिनीं नखान् द्रष्टाकरालीश केशांश चैवर्ध्वा केशिनीं रोमकूपे स्कोवेरी त्वचं वागीश्वरी तथा रक्तमज्जावसाम् सान्यस्थि मेदांसि पार्वतीं अन्ध्राणि कालरात्रि पितं च मुकूटेश्वरीं परमावती परमकोशे कफे चूडामणि तथा ज्वालामुखी नखा ज्वालाम् अविद्या सर्वसन्दिशो शुक्रं ब्रह्माणि मे रक्षे छायं क्षत्रेश्वरी तथा अहंकारं मनः बुद्धिं रक्षण मे धर्मधारिणीं प्राणां पानौ तथा व्यानम् उदानं च समानकं वज्रहस्ता च मे रक्षितप्राणं कल्याणशोभनारसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्वं रजस्तमश्चैव रक्षन्नारायणी सदा आयु रक्षित वाराही धर्मं रक्षित वैष्णवीं यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च गृहिणीं गोत्रामिन्द्राणि मे रक्षेत् पशून् मे रक्षन्निके पुत्रं रक्षन्महालक्ष्मीर्भार्यां रक्षित भैरवीं पन्थानं सुपथा रक्षन्मर्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यथस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनीं पादमेकं न गच्छेतु यदीक्षेषु भवमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निशितं परमैश्वर्यम् अतुलं प्रापश्यते भूतले पुमान् निर्भयो जायते मर्त्याः संग्रामे स्वपराजितः त्रैलोक्ये भवेत्पूज्याः कवचेनावृतः पुमान् इदं तु दिव्याः कवचं देवानामुपदुर्लभं यः पठति प्रायतो नित्यं त्रिसन्ध्यं श्रद्धोयान्वितः दैवी कला भवेत् तस्य त्रैलोक्ये स्वपराजितः जीवेत् परशतं साग्रमापमृत्यो विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्वथावारं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रायन्त्राणि भूतले भूचरः खेचरा चैव जलजाचोपदेशिकः सहजाकुलजामाला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यस्य महाबलः ग्रहभूतापि साञ्चास्य यक्षगन्धर्वराक्षसः ब्रह्म राक्षसवेतालाः कूष्माण्डा भैरवादयः न सन्ति दर्शनाथस्य कवचैर्हृदि संस्थिते मानोऽनन्तिर्भवेद् राज्ञस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कृते मन्यतभूतले जपतसप्तशतीं चण्डीं मृत्वा तु कवचं पुरा यावद्भूमण्डलं धाते स शैलावनकाननं तावत्तिष्ठति मे धन्यायां सन्ततिः पुत्रपौत्रिके देहान्ते परमं साधानं यत्सूरैरविदुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मूर्ते ओ महादेव्यै नमः।